नमस्सर्वेभ्यः। अद्य प्रौढमनोरमायाः हल्सन्धि प्रकरणे प्रथमः पाठः। जुलै मासस्य 12 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। ध्यायन् ध्यायं परं ब्रह्म स्मारं स्मारं गुरोर्गिरः। सिद्धान्तकौमुदी व्याख्यां कुर्मः प्रौढमनोरमाम्। हल्सन्धि प्रकरणमारभ्यते। स्तोश्चुनाश्चुः इति प्रकरणे प्रथमं सूत्रम्। स्तोः सकारतवर्गयोः, श्चुना शकारचवर्गाभ्यां योगे, श्चुः शकारचवर्गौ स्तः इति सूत्रार्थः। तत्र स्तोः इत्यस्ति पुल्लिङ्गे षष्ठीविभक्तौ एकवचननिर्देशः। यथा गुरोः तथा स्तोः स्तु इति प्रातिपदिकस्य षष्ठ्येकवचने रूपम्। किन्तु इदम् उपपद्यते वा इति प्रश्नः। यतोहि स्तोः इत्यत्र कः विग्रहः? यदि स च तुः च स्तुः इति इतरेतरद्वन्द्वः क्रियते तदा किं भवति? द्विवचनं भवेत्। रामश्च कृष्णश्च रामकृष्णौ यथा तथा स च तुश्च स्तु स्तुः स्तु स्तवः गुरुः गुरुगुरवः इतिवत्। द्विवचने षष्ठीद्विवचने स्त्वोः गुरोः गुरुवोः गुरूणां तथा स्तोः स्त्वोः इति भवेत्। यदि इतरेतरयोगः तर्हि द्विवचनं श्रूयेत। अथवा यदि समाहारद्वन्द्वः क्रियते स च तुः च अनयोः समाहारः इति तदा तु एकवचनम् उपपद्यते। पाणी च पादौ च एतेषां समाहारः पाणिपादम्। समाहारद्वन्द्वस्य नित्यम् एकवचनम्, अतः एकवचनम् उपपद्यते, किन्तु नपुंसकलिङ्गं स्यात्। समाहारद्वन्द्वस्य सनपुंसकम् इत्यनेन नित्यं नपुंसकत्वं विधीयते। यदि नपुंसकलिङ्गं तर्हि षष्ठ्येकवचने स्तुनः इति रूपं स्यात्। मधु मधुनी मधूनि तथा स्तु स्तुनि स्तूनि षष्ठ्येकवचने स्तुनः इति रूपम्। Can you all hear me or not? Okay. So yeah, so Krishnan Mahodaya says he cannot hear me. So yeah, I did start with the Mangala Shloka. Could you hear me or not at all? Okay, fine. So we'll continue. So द्वेधापि समस्या अस्ति। यदि इतरेतरद्वन्द्वः तर्हि एकवचनं नोपपद्यते, यदि समाहारद्वन्द्वः तर्हि पुल्लिङ्गं नोपपद्यते। So
either way there is a problem. I mean the nirdesha is not right. तत्र उच्यते स्तोः इति समाहारद्वन्द्वः सौत्रं पुंस्त्वम्. स्तोः इत्यत्र समाहारद्वन्द्वः एव अङ्गीक्रियते. समाहारत्वात् नित्यं नपुंसकम् एकवचनं च स्यात्. तत्र सौत्रं पुंस्त्वम्. वस्तुतः नपुंसकं स्यात् किन्तु पुल्लिङ्गप्रयोगः सौत्रत्वात् साधुः. बिकास् इट् इस् अ सूत्रप्रयोग. यथा दृष्टानुविधिश्छन्दसि भवति इति उच्यते तथा सूत्रेष्वपि क्वचित् सूत्रविरुद्धाः प्रयोगाः दृश्यन्ते. अतः सौत्रत्वात् साधुत्वं वक्तव्यम् इत्यर्थः. अत्र एकः अंशः विध्यातव्यः. अत्र द्वेधापि समस्या अस्ति. इत्युक्ते समाहारद्वन्द्वे कथिते लिङ्गे लिङ्गनिर्देशः न युज्यते. इतरेतरद्वन्द्वे कथिते वचननिर्देशः न युज्यते. तत्र किं वक्तव्यं? किमर्थं पुंस्त्वमेव सौत्रमिति उक्तं, किमर्थम् एकवचनं सौत्रमिति नोक्तम् इत्यत्र एकवचन द्विवचन बहुवचनानि सूत्रसिद्धानि. अर्थात् द्व्येकयोर्द्विवचन एकवचने बहुषु बहुवचनम् इति सूत्रेण वचनं विधीयते. लिङ्गं तु सूत्रेण न विधीयते. भाष्यकारः वदति लिङ्गम् अशिष्यं शासितुं न शक्यते लोकाश्रयत्वात् लिङ्गस्य. लिङ्गस्य लोकाश्रयत्वात् लिङ्गं सूत्रेण न शिष्यते. क्वचिदेव दृश्यते. क्वचित् स्त्रियां क्तिन् इत्युक्ते क्तिन् प्रत्यान्ताः स्त्रीलिङ्गे एव भवन्ति इत्यादि दृश्यन्ते. किन्तु प्रायेण लिङ्गनिर्णयः सूत्रैः न क्रियते. We do not decide gender by sutras. Gender depends mostly on laukika prayoga. Prayogam drishtva eva shabdanam lingam nirniyate. अतः सूत्रप्राप्तस्य बाधनापेक्षया सूत्र अप्राप्तस्य बाधनं वरम्. So rather than disrupting something which is being mandated through a sutra, saying vachana is sautra, that is there is a wrong vachana being employed here, would be saying that it goes against his sutra itself. Tasya sutrasya viruddha prayogah syat. Yadi tu linge भेदः दृश्यते तत्तु लिङ्गं लोकाश्रयम् इति अंगीकृतत्वात्. Since linga has generally been accepted to be dependent on laukika prayoga and not on vyakarana, so it is better to say linga vyatyayah varam. Better to say accept a vyatyaya in linga than accept a vyatyaya in vachana. That is why he opts for samahara dvandva to justify the ekavachana. The linga though is what is should be against, is against what should be, but sautratvat sadhatvam. Stor iti samahara dvandvah sautram pumstvam. Shchuna iti तृतीया विभक्तिः दृश्यते. तृतीया विभक्तेः कोऽर्थः इति चेत् सहयुक्ते प्रधाने इति सूत्रे विनापि तद्योगं तृतीया इति वक्ष्यते. सहयुक्ते इत्यत्र सह शब्दः अस्ति चेत् तद्योगे तृतीया भवति. तद्योगं विनापि सह शब्दे अप्रयुक्तेपि तदर्थसत्वे सहार्थस्य सत्वे तृतीया विभक्तिः उपयुज्यते. रामेण सह गच्छति, रामेण गच्छति उभयत्रापि तृतीया विभक्तिः श्रूयते सहार्थस्य सत्वे. एवमेव अत्रापि श्चुना इत्यत्र तृतीया श्रूयते. श्चुना योगे सह इत्युक्ते योगार्थः indicates association. So विनापि तद्योगं नाम विनापि सह इत्यादि शब्दयोगं विनापि तृतीया सिद्ध्यति इत्यतः श्चुना इत्यत्र तृतीया विभक्तिः. योगः इत्येतत् अध्याहारलभ्यम्. श्चुना किम् इति चेत् श्चुना योगः, श्चुना सह इति अर्थः अध्याहारेण लभ्यते. अत्र स्थान्यादेशयोः यथासङ्ख्यम्. स्थानी नाम स्तु, आदेशः श्चु. सकारस्य स्थाने शकारः आदेशः, तकारस्य स्थाने चकारः, थकारस्य स्थाने छकारः. वर्गेषु तत्तत् स्थानीयानां तत्तत् स्थानीयाः आदेशाः.
सकारस्य शकारः इति स्थान्यादेशयोः यथासङ्ख्यम्. So it's according to the order. निमित्तकार्येणोऽस्तु न, किन्तु श्चुना इत्यस्ति. स्थानी स्तु, निमित्तं श्चु, आदेशः श्चु. So there is a one-to-one association between the sthani and the adesha, but not between the sthani and the nimitta. That is, it is not that only when sakara is followed by shakara there is chutva. When sakara is followed by sha or any of chavarga, you have chutva for sakara. Similarly, when takara is followed by either sha or chavarga, any of the letters. So nimitta karyenostu यथा संख्यम नास्ति. यथा सकारस्य शकारे परे एव श्चुत्वं, तकारस्य चकारे परे एव श्चुत्वम् इति नियमः नास्ति. कथं ज्ञायते? किमर्थं स्थान्यादेशयोरेव यथा संख्यम् इति चेत् शात् इति ज्ञापकात्. अग्रे शात् इति सूत्रम् उच्यते. शात् परस्य तवर्गस्य चुत्वं न स्यात् इति निषेधः. श्चुत्वनिषेधः तेन सूत्रेण विधीयते. शकारात् परस्य तवर्गस्य चुत्वं न स्यात्. यदि शकारेण योगे सकारस्यैव श्चुत्वं, यदि निमित्तकार्यणोः यथासङ्ख्यम् अस्ति तर्हि शकारेण योगे सकारस्यैव श्चुत्वं प्राप्नोति, तवर्गस्य चुत्वं न प्राप्नोत्येव. तथा सति निषेधः व्यर्थः. यदि निमित्तकार्यणोः यथासङ्ख्यं तर्हि शकारात् सकारे परे एव श्चुत्वप्रसक्तिः, तवर्गे परे श्चुत्वस्य प्राप्तिरेव नास्ति. प्राप्तिपूर्वकः निषेधः. प्राप्तिं विना निषेधस्य सार्थक्यं नास्ति. अतः यदि निमित्तकारिणोः यथासङ्ख्यमस्ति तर्हि शात् इति निषेधः व्यर्थः. व्यर्थं स ज्ञापयति. निमित्तकारिणोः यथासङ्ख्यं नास्ति. सकारस्य शकारे परे शकारेण योगे चवर्गेण योगे वा श्चुत्वं भवति. अल्पाच् तरम् इत्यादौ तु सौत्रत्वात् श्चुत्वं न. अल्पाच् तरम् इत्यस्ति. चकारः अस्ति, तरम् इत्यत्र तकारः. चकारेण योगे तकारस्य श्चुत्वं स्यात् किल इति प्रश्नः. वस्तुतः भवेत्, सौत्रत्वात् नास्ति. सौत्रत्वात् धातुत्वं. तज्ज्ञानम् इत्यादौ तु भवत्येव. तद् ज्ञानं, दकारस्य जकारे परे जकारादेशः तज्ज्ञानम् इति भवति. स्तोः श्चौ श्चुः इति सुवचम्. श्चुनाश्चुः इत्यपेक्षया श्चौ श्चुः इत्येव वक्तुं शक्यते. लाघवमस्ति. So instead of 2 syllables he can utter 1 syllable. श्चौ श्चुः. तथा प्रश्नः, श्चुनाश्चुः इत्युक्तस्य किं प्रयोजनं? किमर्थं तत्र तृतीया विभक्तेः कः विशेषः? What is the purpose of Panini using तृतीया here? कः विशेषः साध्यते तृतीया विभक्त्या श्चुनाश्चुः इति उक्तत्वात्? Can somebody tell? He usually uses saptami, right? Atra tritiyayaha ko visheshah? Satyam. Both. Yes. It's because the shchutvam can be before or after the letter concerned. Exactly. Either when sakara is followed by shchu or preceded by shchu, we have श्चुत्वा. अतएव न तु श्चौ परे किन्तु श्चुना योगे पूर्वस्यापि श्चुत्वं भवति, परस्यापि श्चुत्वं भवति. तन्निमित्तं तृतीया विभक्तिः इति अङ्गीक्रियते. किन्तु दीक्षितैरुच्यते श्चौ श्चुः इति उक्तेपि सोऽर्थः सिद्ध्यति. कथं? न च तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषोपस्थानेन यज्ञः याच्या इत्यादि न सिद्ध्येत्. किमस्ति? तस्मिन्निति निर्दिष्टे पूर्वस्य सप्तमी निर्देशे शकारचवर्गाभ्याम् अव्यवहित पूर्वस्यैव कार्यं स्यात्. स एव तदर्थमेव तृतीया विभक्तिः उपयुक्ता. अव्यवहित पूर्वस्यैव कार्यं स्यात्, न परस्य. शकारचवर्गाभ्यां परस्य स्तोः श्चुत्वं न स्यात्.
किल यथा अत्र अस्ति यज् नः नङ् इति प्रत्ययः यज् न इति स्थिते जकारात् परस्य नकारस्य श्चुत्वं क्रियते अर्थात् जकारे जकारः पूर्ववर्णः तस्मात् परस्य नकारस्य ञकारः क्रियते यज्ञः एवं याच्ञा चकारात् परस्य नकारस्य श्चुत्वं क्रियते एतादृशेषु स्थलेषु का गतिः इति प्रश्नः तस्मिन् इति निर्दिष्टे इति परिभाषोपस्थानेन यज्ञः याज्ञा इति न सिद्धेत् इति न किमर्थम् शात् इति लिङ्गेन तस्याः इह अनुपस्थानात् पुनः शात् इत्येतत् ज्ञापकत्वेन स्वीक्रियते किमुच्यते शात् परस्य तवर्गस्य चुत्वं न स्यात् यदि पूर्वस्यैव कार्यं परस्य कार्यं न प्राप्नोति तर्हि चुत्वस्य प्राप्तिरेव नास्ति यदि स्तोः श्चौश्चुः इत्युच्यते तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषाम् आश्रित्य अव्यवहितपूर्वस्यैव कार्यं स्यात् इति यदि निर्णीयते तर्हि अत्र प्राप्तिरेव नास्ति शात् परस्य तवर्गस्य तर्हि कुतो निषेधः निषेधः व्यर्थः व्यर्थं सज्ञापयति सा परिभाषा अत्र नोपतिष्ठते श्चु इति निमित्तमात्रं निमित्तेन योगे पूर्वस्यापि भवति परस्यापि भवति इति ज्ञापकेन ज्ञातुं शक्यते अतः श्चुना इति तृतीया एव उपयोक्तव्या इति नास्ति इति दीक्षितानाम् अभिप्रायः न च स्तोश्चौश्चुः इति सुवचं न च तस्मिन् इति निर्दिष्टे इति परिभाषोपस्थानेन यज्ञः याच्ञा इत्यादि न सिद्धेत् शात् इति लिङ्गेन तस्याः इह अनुपस्थानात् तस्याः नाम परिभाषायाः तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषायाः इह अनुपस्थानात् सा परिभाषा अस्मिन् सूत्रे न प्रवर्तते अतः पूर्वस्यापि भवति परस्यापि भवति इति निर्णेतुं शक्यम् अग्रिमं सूत्रमस्ति ष्टुना ष्टुः स्तोः इत्यनुवर्तते इहापि कार्yi निमित्तयोः यथासङ्ख्यं न कार्yi नाम स्तु तथा निमित्तं ष्टु कार्yi निमित्तयोः यथासङ्ख्यं नास्ति स्थान्यादेशयोरेव यथासङ्ख्यम् अत्र कथं ज्ञायते इति प्रश्नः पूर्वसूत्रे तु शात् इति ज्ञापकमाश्रित्य यथासङ्ख्यं नास्ति इति निर्णीतं यदि यथासङ्ख्यं तर्हि निषेधः व्यर्थः इति अत्र कथं चेत् तोषि इति ज्ञापकात् अत्रापि निषेधसूत्रमेव ज्ञापकमस्ति तोषि तवर्गस्य षकारे परे नष्टुत्वम् तोः षि षकारे परे ष्टुत्वं निषिध्यते यदि तवर्गस्य तकारस्य टकारे परे क्षम्यतां यदि सकारस्य षकारे परे एव ष्टुत्वं तकारस्य टकारे परे एव ष्टुत्वम् इत्यादि यथासङ्ख्यमस्ति तर्हि तवर्गस्य षकारे परे ष्टुत्वस्य प्राप्तिरेव नास्ति यदि प्राप्तिर्नास्ति तर्हि निषेधः व्यर्थः व्यर्थं सज्ञापयति यथासङ्ख्यं नास्ति ष्टौष्टुः इति स्वचं तत्र यथा ष्टौष्टुः अत्रापि ष्टौष्टुः इति वक्तुं शक्यते ईट्टे ईष्टे इत्यादौ न पदान्तात् इति ज्ञापकान् न दोषः पदान्तात् टवर्गात् परस्य तोः टुत्वं निषिध्यते न पदान्तात् टोः पदान्ते यः टवर्गः तस्मात् परस्य ष्टुत्वं निषिध्यते यदि पूर्वस्यैव कार्यं तर्हि अत्र ष्टुत्वप्रसक्तिरेव नास्ति इफ् सप्तम्यां प्रयुक्तायां यदि पूर्वस्यैव कार्यम् इति निश्चीयते तर्हि अत्र प्राप्तिरेव नास्ति टवर्गात् परस्य ष्टुत्वप्राप्तिरेव नास्ति निषेधः व्यर्थः व्यर्थं सज्ञापयति ष्टुना योगे अर्थात् सप्तमी भक्तो प्रयुक्तायामपि ष्टुना योगे इत्येषः अर्थः ज्ञायते ज्ञापयितुं शक्यते ईट्ते स्थिते टकारात् परस्य तकारस्य ष्टुत्वं भवति अत्र पदान्तत्वं नास्ति पदान्ते एव निषेधः अत्र पदान्तत्वं नास्ति अतः ष्टुत्वं भवति ईट्टे एवं ईष्टे इत्यादिषु भवति
सर्पिष्टमम् इति उदाहरणं दत्तम्. सर्पिस्तमं पदान्ते किं सर्पिष्टमं. ह्रस्वात्तादौ तद्धिते इति षत्वं. सर्पिस् इत्यस्ति. ह्रस्वात्तादौ तद्धिते इति षत्वं. सर्पिष् तमं. ततः ष्टुत्वे कृते सर्पिष्टमम्. ततः प्रत्यये भाषायां नित्यम्. This is a vartika on yaronunasike anunasiko va. Yaraha anunasike anunasikaha. विकल्पेन विधीयते. यर्वर्णस्य अनुनासिके परे विकल्पेन अनुनासिकादेशः. भाषायाम् अर्थात् लौकिकप्रयोगे प्रत्यये परे if followed by an anunasika in the pratyaya nityam अनुनासिकादेशः. प्रायेण विकल्पः एतद् मुरारिः एतन् मुरारिः इत्यत्र विकल्पः. यदि प्रत्ययः तन्मयं चिन्मात्रम् अथवा चिन्मयं तन्मात्रं यत्किमपि मयट् इति प्रत्ययः मात्रच् इति प्रत्ययः प्रत्ययस्य अनुनासिके परे नित्यम् अनुनासिकादेशः इति वार्तिकम्. प्रत्यये भाषायाम् इति. यत्तु प्राचा मयटि नित्यम् इति पठितम्. यच्च हलन्तप्रकरणे षण्णां षड्णाम् इति उदाहृतम्. यच्च यरोनुनासिके इति वानुनासिकः इति तत्र व्याख्यातम्. तत्सर्वं भाष्यविरोधादुपेक्ष्यम्. प्राचा नाम प्रक्रियाकौमुदीकारेण प्रत्यये भाषायां मयटि नित्यम् इति पठ्यते. इदं वार्तिकं प्रत्यये नित्यम् इति न पठ्यते. मयटि नित्यम् अर्थात् मयट् प्रत्यये परे एव नित्यम् अनुनासिकादेशः. चिन्मयम् इत्यादिषु तत्रैव नित्यम् अनुनासिकादेशः इति तेन स्वीक्रियते. तेन किं भवति अन्येषु प्रत्ययेषु परेषु नित्यम् अनुनासिकत्वं नास्ति. तथा सति शश् शब्दः तस्य षष्ठी बहुवचने शश् नाम जष्ट्वे कृते षड् नाम इत्यस्ति. तत्र षण्णां षड्णाम् इति रूपद्वयम् उदाह्रियते. मयट् प्रत्यये परे एव नित्यमनुनासिकः. अतः नाम इत्येतस्मिन् परे यरोनुनासिके अनुनासिको वा इत्यनेन वा अनुनासिकः विकल्पेन अनुनासिकादेशः. अतः षण्णां षड्णाम् इति रूपद्वयम् इति प्रक्रियाकौमुद्याम् उच्यते. तत्सर्वं भाष्यविरोधादुपेक्ष्यम्. भाष्ये तु सर्वेषु अनुनासिकादिप्रत्ययेषु परतः नित्यमेव अनुनासिकः विधीयते, न तु विकल्पेन, न तु मयटि परे एव. Not just mayat when followed by any pratyaya beginning with anunasika, this sandhi is made compulsory in the bhashya. Therefore the vartika is pratyaye bhashayam nityam na tu mayati eva. अतः षण्णां षड्णाम् इति रूपद्वयमपि असाधु. षण्णाम् इति एकमेव रूपं. नामी इति प्रत्ययः तस्मिन् परे नित्यम् अनुनासिकः. षण्णाम् इति एकमेव रूपम्. कौमुद्याम् अत्र एकः प्रश्नः उत्थाप्यते. कथं तर्हि मदोदग्राः ककुद्मन्तः इति. ककुद्मन्तः इति रूपम्. ककुत् इत्यस्मात् मतुप् प्रत्ययः. ककुद्मान् ककुद्मन्तो ककुद्मन्तः. यदि नित्यम् अनुनासिकः मतुप् प्रत्ययः प्रत्ययस्य अनुनासिके परे नित्यम् अनुनासिकसन्धिः यदि स्यात् तर्हि ककुद्मन्तः इत्येव स्यात्. ककुद्मन्तः इति रूपं न स्यात्. कथं तस्य प्रयोगस्य समर्थनम् इति प्रश्ने यवादिगणे दकारनिपातनात् इति उक्तम्. मादुपधायाश्च मतोर्वो अयवादिभ्यः इति सूत्रमस्ति. मतुप् प्रत्ययस्य मकारस्य स्थाने वकारादेशः विधीयते. यथा गुणवान् इत्यादिषु. तत्र अयवादिभ्यः यवादिगणे ये शब्दाः पठिताः तद्भिन्नेभ्यः एव मतोः वकारादेशः इति. तत्र यवादिगणे ककुद् इति शब्दः पठितः. अर्थात् ककुद् शब्दात् परस्य मतुप्रत्ययस्य वकारादेशः न भवति. अत एव ककुद्वान् इति न ककुद्मान्. तस्मिन् गणे दकारनिपातनात् ककुद् इति दकारेण सहितः शब्दः पठितः, न तु ककुत् इति तकारान्तः. अतः अत्र मतुप्रत्यये परे अस्य दकारान्तत्वमेव इति ज्ञायते.
अतः ककुत्मन्तः इत्येव साधु यवादिगणे दकारनिपातनात् यवादिगणे इति. So that is one solution which was offered in the Kaumudi. मनोरमायाम् अन्यदपि समाधानम् उच्यते. यचिभं तसौ मत्वर्थे इति संहितया पाठे तसौ इति तात्पूर्वं दकारं प्रश्लिष्य भत्वेनापि एतत् समाधातुं शक्यम्. भसंज्ञा पदसंज्ञा इति द्वयमस्ति. सुप्तिङन्तं पदं स्वादिशु सर्वनामस्थाने नहक्ये सिति च इति पदसंज्ञा. यचिभं तसौ मत्यर्थे यकारादिषु अजादिषु प्रत्ययेषु पदेषु पूर्वं भसंज्ञं स्यात्. तसौ मत्वर्थे मत्वर्थे तस् प्रत्यये परे अपि भसंज्ञा इत्यस्ति. तत्र तसौ इत्यत्र तात् पूर्वं दकारं प्रश्लिष्य दकारात् पूर्वं कश्चन दकारः अस्ति इति प्रश्लेषः क्रियते. तस्य दकारस्य चर्त्वं भवति. तकारद्वयमस्ति. यचिभन्तसौ इत्यत्र झरोझरिसवर्णे इत्यनेन तस्य तकारस्य लोपः. So we don't hear that takara, additional takara or dakara. We have dakara is converted to takara and then is deleted. So we don't hear it. Samhitaya pathe. Sutranam samhita pathaha ityasti. So I mean Panini did not demarcate the sutra. He just went on telling them in one series. Vrithiradai jateng guna eko guna vritti etc. It's only the later Vritikaras who have bifurcated the sutras. So संहितया पाठे यचिभं तसौ मत्वर्थे इति यचिभम् इति एकं सूत्रं तसौ मत्वर्थे इति अपरं सूत्रं. तत्र यदा संहितया पाठः क्रियते तदा तसौ इति तकारात् पूर्वं दकारः प्रश्लिष्यते. अर्थात् अस्ति किन्तु लुप्तः इति अङ्गीक्रियते. तदा किं भवति? दकारान्तस्य मत्वर्थे प्रत्यये परे भसंज्ञा विधीयते. भसंज्ञा पदसंज्ञायाः बाधिका. भसंज्ञा is always an exception to पदसंज्ञा. आकडाराद् एका संज्ञा इति उक्तत्वात् पदसंज्ञा भवति अथवा भसंज्ञा. So they are mutually exclusive. So if there is bhasamnya which is being given here, then it is not pada. यरोनुनासिके अनुनासिको वा इत्यत्र पदान्तस्य इति अनुवृत्तिः अस्ति. यरः पदान्तस्य अनुनासिके परे इति अत्रापि प्रत्ययभाषायां नित्यम् इति तत्सूत्रस्थं वार्तिकं. तत्रापि पदान्तस्य एव विधीयते. अर्थात् हलादौ प्रत्यये परे पदसंज्ञा भवति. पदसंज्ञायां सत्यां तत्र नित्यम् अनुनासिकः इति. अत्र यदि भसंज्ञा अस्ति इति अङ्गीक्रियते तर्हि पदत्वं नास्ति पदान्तत्वं नास्ति इत्यतः इदं वार्तिकं न प्रवर्तते इति वक्तुमपि शक्यम्. यचिभं तसौ मत्वर्थे इति संहितया पाठे तसाविति तात्पूर्वं दकारं प्रश्लिष्य भत्वेन अपि एतत् समाधातुं शक्यम्. एकं तु यवादिगणे दकारनिपातनम् इति अङ्गीकर्तुं शक्यते अथवा दकारप्रश्लेषेण अत्र अनुनासिकः निवारयितुं शक्यः. भसंज्ञया पदसंज्ञा बाध्यते इत्यतः. अग्रिमं सूत्रमस्ति उदः स्थास्तम्भोः पूर्वस्य. उदः स्थास्तम्भोः पूर्वस्य इति उच्यते. पूर्वस्य किम् इति प्रश्नः. सूत्रार्थे तु पूर्वस्य सवर्णः इति पूर्वसवर्णः विधीयते. कथं पूर्वसवर्णः इति प्रश्नः. अनुस्वारस्य ययि परसवर्णः इत्यस्ति. परस्य सवर्णः इति पृथक् नास्ति. परसवर्णः इति एकमेव पदम्. अनुस्वारस्य ययि इत्यत्र समस्तमपि सवर्णग्रहणम् इह निष्कृष्य सम्बध्यते. We take only the savarna as anuvritti. Ekadeshe swaritatva प्रतिज्ञानात्. Generally, when we are taking anuvritti, we take complete padas as anuvritti.
सम्पूर्णस्य पदस्यैव अनुवृत्तिः अङ्गीक्रियते क्वचित् एकदेशोऽप्यनुवर्तते इत्यस्ति. In a few cases we take only a part of a samastapada from anuvritti. अत्र वस्तुतः यदि अनुवृत्तिः पदस्य स्वीक्रियते तर्हि परसवर्णः इति पूर्णम् अनुवर्तेत, किन्तु अनुवृत्तिः अङ्गीक्रियते केवलं सवर्णः इत्यस्य. एकदेशे स्वरितत्वप्रतिज्ञानात्. स्वरितेनाधिकारः इति सूत्रम्. सूत्रे किं पदम् अनुवर्तते इत्यत्र यः यत् पदं स्वरितस्वरेण उच्चारितं तदेव अनुवर्तते इति अर्थः. अत्र तु एकदेशे स्वरितत्वम्, अर्थात् सवर्ण इत्यत्रैव स्वरितत्वमस्ति. अतः यद्यपि समस्तं पदं तथापि केवलं सवर्णम् इति अनुवर्तते, पूर्वस्य इत्यनेन सम्बध्यते. अनुस्वारस्य ययि इत्यत्र समस्तमपि सवर्णग्रहणम् इह निष्कृष्य सम्बध्यते एकदेशे स्वरितत्वप्रतिज्ञानात् इत्याशनेनाः पूर्वसवर्णः स्यादिति. अत एव सूत्रार्थः कथं दीयते, उदः परयोः स्थास्तम्भोः पूर्वसवर्णः स्यात्, पूर्वस्य सवर्णः पूर्वसवर्णः स्यात् इति अर्थः स्वीक्रियते. अत्र अघोषस्य महाप्राणस्य सस्य तादृश एव थकारः. सकारस्य पूर्वसवर्णः क्रियते. कः भवेत्? पूर्वः नाम दकारः अस्ति. कः दकारस्य सवर्णः इति चेत् अघोषस्य महाप्राणस्य सस्य. स्थानं तु समानमस्ति, सर्वेषां दन्ताः स्थानम्. अतः स्थानेन प्रयत्नेन वा आभ्यन्तरप्रयत्नेन वा निर्णयः कर्तुं न शक्यः. सर्वेपि स्पृष्टाः, सर्वेपि दन्त्याः. तर्हि कथं निर्णयः इति चेत् बाह्यप्रयत्नैः. बाह्यप्रयत्नास्तु आन्तरतम्यपरीक्षायाम् उपयुज्यन्ते इत्युच्यते. तत्र सकारस्य अघोषः, विवारः श्वासः अघोषः इति एकः प्रयत्नः, महाप्राणः इत्यपरः प्रयत्नः. अघोषस्य महाप्राणस्य सस्य त थ द ध न इत्येतेषु अघोषवर्णौ द्वौ, तकारः थकारश्च. तत्र महाप्राणः थकार एव. अतः अघोषस्य महाप्राणस्य सस्य तादृशः नाम अघोषः महाप्राणः थकारः आदेशत्वेन भवति. अघोषस्येत्यादि एतेन सस्य तकारः इति प्राचां ग्रन्थाः प्रत्युक्ताः. So in a few earlier texts it is said that sakara gets takara, अल्पप्राण तकारः आदेशः भवति इति कैश्चिदुच्यते. प्रत्युक्ताः नाम प्रत्युत्तरितः, it is answered or countered by this, because antaratamya is with thakara and not with takara. Therefore the adesha is mahaprana thakara. यदपि इह चयोद्वितीयाश्चरी इत्यस्य उपन्यसनं तत् अतिरभसात्. एकं वार्तिकमस्ति, चयोद्वितीयाश्चरी पोष्करसादेरिति वाच्यम् इति वार्तिकम्. किमुच्यते? चयः, चैवर्णानां शरीपरे द्वितीयाः, चै इत्यत्र वर्गप्रथमाः निर्दिश्यन्ते, च ट त क प, तेषां द्वितीयाः वर्गद्वितीयाः ख फ छ ठ थ इत्येते आदेशाः भवन्ति. शरि, शर्वर्णे परे पौष्करसादेः, पौष्करसादिः नाम कश्चन आचार्यः, आचार्यस्य नाम. तन्मते चयोद्वितीयाः भवन्ति. किम् उच्यते प्राग्भिः? सो द अभिप्राय of some of the earlier texts is this. उदस्थानम् इत्यस्ति, खरिचा इत्यनेन चर्त्वं क्रियते. उत् स्थानम्, उदस्थास्तम्भोः पूर्वस्य इत्यनेन सकारस्य पूर्वसवर्णः क्रियते, थकारादेशः. उत् थ स्थानम्. तत्र किमुच्यते? पूर्वसवर्णः असिद्धः. खरिचा इत्येतद्दृष्ट्या पूर्वसवर्णः असिद्धः, बिकास् इट् कम्स् लेटर्. अतः असिद्धत्वात् उत् स् स्थानम्. तकारः चैवर्णः, तस्मात् सकारः शर्वर्णपरकत्वम् अस्ति. अतः पूर्वसवर्णस्य असिद्धत्वात् सकारं निमित्तीकृत्य, शर्वर्णः अस्ति इति निमित्तीकृत्य चयोद्वितीयाश्चरी इत्यनेन उदः तकारस्य, सो दिस् तकार
can be replaced by thakara optionally iti pracham abhiprayah. Kintu एतद् वार्तिकं चयोद्वितीयाश्वरी इति वार्तिकं नादिन्याक्रोशे पुत्रस्य इति सूत्रे पठितं. Right? So that vartika has been in the bhashya. If you look at the bhashya, that vartika has been included in the sutra Nadinyakroshe Putrasya, which is 8.4.48. Right? Now, Nadinyakroshe Putrasya iti sutre patitam vartikam prati chartvam api asiddham. Not just Parasavarna, or sorry, Purva Savarna. Chartva is also asiddha because it is 8.4.48 and Chartva is 8.4.55. So according to this Vartika, Chartva itself has not taken place. It is Dakara. Dakare sthite Chayaha eva abhavat. Chaivarnaha eva nasti ityataha Dvitiyadesha prasaktireva na. So there is absolutely no way of converting it to a Dvitiya Varna, Varga Dvitiya, because there is no Chai at all. Chartva itself is asiddha. Chartasya asiddhatvat Chai Varnaha eva nasti. Tarhi katham Chayodvitiyaha ityasya pravritti prasangaha. Atayeva atirabhasat. It's an absolute error to bring in Chayodvitiyaha here. अग्रिमं सूत्रमस्ति षष्ठोटि पदान्ताज्झयः परस्य शस्य छः वा स्यात् अटि इति सूत्रार्थः. दस्य चुत्वेन जकारे कृते इत्यस्ति. तद् शिवः इति तत्र स्तोश्चुनाश्चुः इत्यनेन श्चुत्वं क्रियते तज् शिवः. ततः खरिच इत्यनेन चर्त्वं खरिपरे झलां चरस्युः इत्यनेन इति जकारस्य चकारः. तद् शिवः. स्तोश्चुनाश्चुः इत्यनेन श्चुत्वे दकारस्य जकारः तज् शिवः. जकारस्य खरिच इत्यनेन चर्त्वे तच् शिवः. इदानीं षष्ठोटि छयः परस्य शस्य छः वा स्यात् अटि इति उक्तत्वात् विकल्पेन छकारादेशः तच्छिवः तदभावे तच्छिवः इति रूपद्वयम्. तच्छिव इति यत्तु प्राचा. Okay, so this is the prakriya. What happens? There is adau dakarah asti tad shabdah, adau stoshchunashchuh, tatah kharicha, tatah shashchoti. Always in the Siddha Kanda we apply sutras according to the order. That is, first sutra should apply first and latter sutra will apply later. So 8.4.40, then 55, then 63. Because the latter sutra is asiddha. Okay, so earlier sutra will apply first. Yattu pracha. So in Prakriya Kaumani, tat shivaha ityatra jashtve krute kharicha ityuktam tanna. So how is the Prakriya given there? Tat shivaha. There is first takaranta. You do jashtva by jhalam jashvante. So it becomes tad shivaha. Then you apply kharicha. It becomes again tat shivaha. Then we do shchutva. It becomes tach shivaha. Tatah chatvam tach shivaha. First you do jashtva, chartva, then shchutva, chatva. That is the order which is given there. Yattu pracha tat shivaha ityatra jashtve krute kharicha iti uktam tanna. So that is not right. Why? Tado dantatvena. The tad shabda is dakaranta, not takaranta. Tadah dantatvena jastvopanyasa vayyarthyat. So we cannot start with tat shivaha. Okay, since it is tad shabda, we start with dakara itself. Tado dantatvena jastvopanyasa vayyarthyat. So it is pointless to say that there is jastva because tad is already dakaranta. Yattu tat pautrena uktam. Now, one of the grandsons of Ramabhadra Dikshita, who has written a commentary on Prakriya Kaumudi, he says, Tado vavasane iti chartve paschat shivaha ityanena sambandhe jhalam jashonte iti jashtve kharicha iti chartvam iti tad atisthaviyaha.
अत्यन्तं प्रामादिकः इत्यर्थः. किमुच्यते तेन? सत्यं तद् इति दकारान्तः शब्दः, किन्तु वामसाने इति सूत्रमस्ति. अवसाने झलां चरः वा स्युः. So you have tad tat. If there is nothing else that follows, there can be both forms. There can be optional chartvang to say tat or tad. Vavasane iti chartve. So first we apply vavasane. It becomes tat. Paschat shivaha ityanena sambandhe. So initially we have only tad shabda. So it becomes tat by vavasane. Then we bring in shiva shabda. Paschat shiva ityanena sambandhe. Jhalam jashonte iti jashtve. Now there is takara. So now we apply jhalam jashonte to have tad. Then kharicha iti chartvam. So that is what he explains. Tat atisthaviyaha. It's totally wrong. Why? Jashtvam prati avasane chartvasya apavadatvat. You have jhalam jashonte. Padante jhalam jashah syuhu. Avasane vikalpena charaha. So vavasane is an exception to jashtva. So you cannot apply chartva and then apply jashtva also. Since it is chartva is an exception to jashtva. Chartva jashtvam prati apavadatvat. Yadi chartvam bhavati tarhi jastvasya prasaktir nasti. Jashtvam prati avasane chartvasya apavadatvat. Jashtve shiva shabda anapekshanacha. There is also one more thing wrong. He says vavasane iti chartve paschat shiva ityanena sambandhe jhalam jashonte iti jashtvam. It is when you bring in the shiva shabda, then we do jhalam jashonte. But jhalam jashonte does not require shiva. It does not require anything to be followed. It just says padante jhalam jashah syuhu. There is no other nimitta. Shiva shabda is not a nimitta for jashtva. So it's just padante. At the end of a pada, if there is jal, it is converted to jash. There it is not necessary to have another word. Shiva shabdena sambandhe jashtvam ityasya korthaha. Jashtve shiva shabda anapekshanat. Jashtvam prati shiva shabdasya apeksha eva nasti. Ataha shiva shabdena sambandhe jashtvam iti kimartham. Tadapi nasti. Kincha avasane chartvam jashtvam prati apavadaha. अतः चर्त्वे कृते जष्ट्वम् इत्यपि न युज्यते. अपरञ्च भाविनि अवसानभङ्गे. Yes, and of course there is the problem that chartva is 8456. Once you apply vavasane, you cannot apply jhalam jashonte because the vavasane itself is asiddha. No, that is the problem. Vavasane is an apavada. Okay, so in the tripadi, if there is utsarga apavada bhava, then there is no asiddhatva. That is a siddhanta. If there is utsarga and apavada, then we say there is no asiddhatva. So vavasane is an apavada to jhalam jashonte. So there is no asiddhatva. But anyway, since it is apavada, you cannot apply jhalam jashonte once we apply vavasane. Okay. And the third problem with this is bhavini avasana bhange vavasane ityasya purvam apravrittescha. Avasanam namakorthaha viramaha avasanam. Agre kopi varanaha nasti ityeva arthaha avasana shabdasya. Bhavini avasana bhange. When we know, when another word is going to come, like tad ityasti tataha shiva shabdena sambandhaha bhavishyati. Bhavini avasana bhange. Tena avasanasya bhangam bhavati. Because it is no longer avasana. As soon as you bring in shiva, it is no longer avasana. Bhavini avasana bhange vavasane ityasya purvam apravrittehe. Vavasane will not apply. We have a paribhasha. Akritavyuhaha paniniyaha. Pravrittasya va nivritti sambhavat. It will either not apply. Even if it applies, it will be nivritti. Nivritti means it will be removed. Even if chartva applies, as soon as the nimitta is lost. Nimitta for chartva is avasana. As soon as avasana is lost, the karya will also be removed. That is what we get by the paribhasha. Akritavyuhaha paniniyaha. Uktancha akritavyuhaha paniniyaha iti kritamapi shastram nivartayanti iti.
कोऽर्थः निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति. अकृतव्यूहाः पाणिनीयाः has two meanings. One says nimittam vinashonmukham drishtva, seeing that a nimitta is about to be destroyed, tat prayuktam karyam, a karya depending on that nimitta will not be done. Okay, that is the easiest. When we know that the avasana is going to be lost, then there is no point in applying vavasane. Tatprayuktam karyam na kurvanti, kritamapi shastram nivartayanti. Even if by some chance we apply vavasane, it will be removed. I mean the chartva, the karya will be removed as soon as avasana is lost. Ataha bhavini avasana bhange vavasane ityasya purvam apravrittehe pravrittasya va nivritti sambhavat. अतः तत्र दकारः एव अस्ति. तद् इत्यत्र दकार एव भवति. जस्त्वम् इति उक्तिः न साध्वी. उक्तञ्च अकृतव्यूहाः पाणिनीयाः इति कृतमपि शास्त्रं निवर्तयन्ति इति च. अन्यथा, if we don't accept this, harirayam ityatrapi, we have harihi ayam. Okay. What is the prakriya in harihi ayam? How do we get refa? हरिः अयम् इति स्थिते कथं हरिरयम् इति भवति, कथं रेफादेशः? Right, so we cannot have rephadesha. Visargasya repham vidhatum kimapi sutram nasti. Kim bhavati atra visarga eva na bhavati. Hari su ayam ityasti supratyayah. Hari su ayam sasajushoruho ityanena rutvam. Hari ru ayam harirayam tavadeva. Tatra visargah na bhavati. Khari avasane pare visarjaniyah vidhiyate. Atra avasanamapi nasti, kharvaranopi nasti. Ataha visargah na bhavati. If there is visarga, we cannot convert harihi ayam to harirayam. There is no sutra which gives repa for a visarga. Here, during the prakriya, visarga itself does not appear because there is no nimitta for the visarga. Anyatha, if we don't accept this, if we accept the same thing here, initially we have hari, only hari. So there is su, avasane visargaha bhavati, harihi ayam. So then if you bring in ayam, how will we get refa? It is impossible to get refa there. Right. Like he said here, say tad, the first initially there is only tad. We apply vavasane, it becomes chartva tat. Then we bring in shiva shabda and then do a karya. If we apply the same logic here, hari ayam, we first convert it to just harihi and then bring in ayam. There is no way to convert it into repa other than removing the visarga. Visarga can be removed by akrita vyuhaha. Kritamapi karyam nivartayanti. So because the nimitta for visarga is lost, the visarga will also be removed and there will be repa. That is the only way to justify this prayoga. Right? Anyatha harirayam ityatrapi tvaduktariitya अर्थात आदौ केवलः हरिशब्दः अवसाने विसर्गः क्रियते त्वदुक्तरीत्या प्रवृत्तो विसर्गः केन वार्यताम्. How can it be removed? It cannot be removed by anything other than saying कृतमपि शास्त्रं निवर्तयन्ति. यद्यपि विसर्गः स्यात् तदपि निवर्तते. निमित्ते विनष्टे विसर्गः निवर्तते अतः रेफः श्रूयते इत्येव वक्तव्यम्. एवमेव अत्रापि यद्यपि तद् इत्यत्र वामसाने इति चर्त्वं स्यात् अवसानभङ्गे जाते चर्त्वमपि निवर्तेत. कथञ्चित् तत्र दकारे एव अस्ति. जष्ट्वस्य उपन्यासः न युक्तः. अथ now he says he offers another solution himself for the pragukti. That is, he says jastva. Okay, maybe jastva can somehow be supported. How? Tanoti iti tat. He says tad iti sarvanama shabda eva na. Forget, it's not a sarvanama. Tanoti iti tad. There is tanu vistare iti dhatuhu. Tasya kvibantam
You add quip pratyaya. Tanoti, विस्तारयति इत्यर्थे तन् धातोः क्विप् प्रत्ययः सर्वापहारी लोपः तन् इत्यस्ति तस्य जष्ट्वेन तद् इति भवति सो तन् इति शब्दः तत्र जष्ट्वं भवति नकारस्य जष्ट्वे दकारः भवति इति वक्तुं शक्यते अथ तनोति इति तद् इति क्विबन्तं ब्रूषे if you argue that it is a kvibanta from tan dhatu then yeah we can have a jashtva एवमपि जष्ट्वेन दकारः अस्तु that first step of saying jashtva is somehow justified चर्त्वे कृतेश्चुत्वम् इति तु न न्याय्यम् but after jashtva you cannot apply chartva and then do shchutva the prakriya given was tat ityasti adau jashtvam tatah chartvam tatah shchutvam iti uktam चर्त्वे कृते श्चुत्वम् इति तु न न्याय्यम् श्चुत्वं प्रति चर्त्वस्य असिद्धत्वात् श्चुत्वा is 8440 and chartva is 55 so once you apply chartva you cannot apply shchutva I mean chartva is asiddha so the correct order is jashtva shchutva then chartva right so you cannot apply shchutva after chartva chartve कृते श्चुत्वम् इति तु न न्याय्यम् श्चुत्वं प्रति चर्त्वस्य असिद्धत्वात् यत्तु नमुने इत्यत्र न इति योगं विभज्य असिद्धत्वम् इह न इति आहुः इति सूत्र नमुने okay so नादेशे कर्तव्ये मुत्वं न असिद्धम् it is after पूर्वत्रा सिद्धम् it is a nishedha to पूर्वत्रा सिद्धा where पूर्वत्रा सिद्धा is prevented in some cases न मुने विशिष्टे पूर्वत्रा सिद्धम् इति न प्रवर्तते इत्यस्ति इत्यत्र न इति योगं विभज्य तत्र योगविभागः क्रियते न पूर्वत्रा सिद्धं न इति कुत्र न इति चेत् यत्र लक्ष्य सिद्धिः इष्यते तत्र न अतः अत्रापि लक्ष्य साधनार्थं we require shchutva once you do chartva you require shchutva therefore we do yoga vibhaga and say there is no asiddhatva यत्तु नमुने इत्यत्र न इति योगं विभज्य असिद्धत्वम् इह न अत्र रूपसाधनार्थं चर्त्वं प्रति चर्त्वस्य श्चुत्वं प्रति असिद्धत्वं नास्ति इति केचन वदन्ति तदपि न असिद्धत्वेपि रूपसिद्धौ निर्बाधायाम् योगविभागस्य अगतिकगतिभूतस्य इह आश्रयणे प्रमाणाभावात् योगविभागः अगतिकगतिः it is a siddhanta yoga vibhaga is employed only in extreme cases where there is no other solution agatika gatihi agatikasya gatihi na vidyate gatihi yasya saha agatikah that there is no other solution at all then we can employ yoga vibhaga which has been again sanctioned by the bhashyakara it's very rare cases where we apply yoga vibhaga because it is an agatika gati okay atra tu asiddhatvepi rupasiddhau nirbadhayam even as asiddhatva remains asiddhatva is as it is that is shutvam prati chartvasya asiddhatvepi rupasiddhau nirbadhayam rupasiddhihi bhavatyeva आदौ श्चुत्वं क्रियते ततः चर्त्वं क्रियते तथापि तच्छिवः इत्येव रूपम् आदौ चर्त्वे कृते ततः श्चुत्वे अपि तच्छिवः इत्येव अतः असिद्धत्वेपि रूपसिद्धौ निर्बाधायाम् योगविभागस्य अगतिकगतिभूतस्य इह आश्रयणे प्रमाणाभावात् so there is no pramana for employing yoga vibhaga here yoga vibhaga can be employed only in the extreme cases where there is no other solution here there is no problem at all you apply shchutva first and then apply chartva everything is fine so why would you want to meddle with this vyavastha of tripadi at all therefore so the prakriya which is given in the earlier text is wrong the actual prakriya is tad shivaha adau shchutvam taj shivaha tataschartvam tach shivaha tatah chatvam tachhivaha ityeva prakriya okay any questions
Okay. We'll stop here. I'm sorry, I'm finishing a bit early today, but I have to go elsewhere. So, adyatra स्थगयामः. अग्रिमवर्गे हल्सन्धिप्रकरणम् अनुवर्तते. ध्यायन् ध्यायं परं ब्रह्म स्मारं स्मारं गुरोर्गिरः सिद्धान्तकौमुदी व्याख्यां कुर्मः प्रौढमनोरमाम्. Oh no, it's not just 1 minute early. The class is supposedly till 7, at least till 6:45. So I'm finishing a bit early today.